स्वरभारती विजयतेतरां सादरं नमोवाचं सुसमर्पये अस्मद्गुरुभ्यः। अद्य वैयाकरणसिद्धान्तकौमुद्याः पूर्वार्धभागे समागतानां किमिति प्रत्युदाहरणानां समीक्षणम् इति शोधप्रस्तावः वर्तते। कश्चन प्रयासः अत्र कृतः दृश्यते। तत्र तावत् आङ्ग्ले विलिखितमस्ति इन् दि क्रिटिकल हाफ ऑफ ग्रामर वैयाकरण सिद्धांत कौमुदी डूइंग ए क्रिटिकल स्टडी ऑफ द किमवर्ड्स एक्सेप्ट द समास एपिसोड ये इति विषयः वर्तते। अग्रे मम मार्गदर्शकाः भवन्ति गुरुवर्याः डॉक्टर पुरुषोत्तम महाभागाः। प्रस्तावनायां तु व्याकरण शब्दार्थः वियांगित्युपसर्गभ्यां कृधातोः करणाधिकरणयोश्च इति सूत्रेण ल्युटप्रत्यये कृते सति व्याक्रियन्ते व्युत्पाद्यन्ते असाधुशब्देभ्यः साधुशब्दाः अनेन इति व्याकरणम्। अर्थात् महाभाष्ये अपि फणिनोक्तं ब्राह्मणेन निष्कारणो धर्मः षडङ्गो वेदो ध्येयो ज्ञेयश्च इति। इत्थं षट्स्वङ्गेषु व्याकरणस्य प्राधान्यमस्ति, अतः प्रधाने च कृतो यत्नः फलवान् भवति। अत्र अनुसन्धानक्षेत्रं मम तु शोधविषयश्चासौ विश्वविद्यालयेन निर्दिष्टानि यानि क्षेत्राणि सन्ति तेषु तृतीयबिन्दौ भारतीयज्ञानपरम्पराणां समालोचनायाः समीक्षा भारतीयशास्त्रीयसाहित्यस्य समीक्षा इत्यत्र अन्तर्भवति मम अयं शोधप्रबन्धः। शोधप्रबन्धस्य औचित्यम् अत्र प्रयोजनम् अनुदिश्य नमन्दोऽपि प्रवर्तते इत्युक्तत्वात् प्रबन्धस्य औचित्यं तु किमपि अस्त्येव, तत् दृश्यते एव, अत्र द्रष्टुं भवन्तः अर्हन्ति। तथापि पठित्वा एकवारं वदामि। अस्य शोधप्रबन्धस्य प्रयोजनं तु वैयाकरणसिद्धान्तकौमुद्याः पूर्वार्धभागे समागतानां किमिति प्रत्युदाहरणानां समीक्षणं वर्तते। तथा च सम्बद्धसाहित्यस्य अध्ययनं यद्विहितमस्ति तदपि अत्र निबद्धमस्ति। अस्य शोधप्रबन्धस्य उद्देश्यानि कानि इति चेत् प्रत्युदाहरणानां किमिति प्रत्युदाहरणानां समीक्षणं तु अस्त्येव, इतोपि वैयाकरणसिद्धान्तकौमुद्याः पूर्वार्धभागे समागतानां किमिति प्रत्युदाहरणानां सङ्ग्रहणं सङ्ग्रहितस्य योग्यतानिरूपणं तथा च सूत्रेषु विद्यमानानां पदानां सरलया भाषया निरूपणं करिष्यते। प्रत्युदाहरणदानेन दीक्षितानाम् आकूतावगमनम् इति अस्य शोधप्रबन्धस्य मुख्यानि उद्देश्यानि विद्यन्ते। अत्र शोधप्रश्नाः इतोपि भवितुमर्हन्ति। कथमिति चेत् शोधकार्यमिदं गुणात्मकशोधान्तर्गतं भवति, अतः गुणात्मकशोधे प्राक्कल्पनानां स्थाने शोधप्रश्नाः निर्मीयन्ते, येषाम् उत्तराणि शोधकार्येण प्राप्तुं शक्यन्ते। प्रत्युदाहरणानाम् आवश्यकता का इति प्रश्नः स्यात्। दीक्षितानां प्रत्युदाहरणदाने चिन्तनशैली कीदृशी आसीत्? आहत्य पूर्वार्धभागे प्रत्युदाहरणानां का संख्या? प्रत्युदाहरणानां सङ्ग्रहणस्य का आवश्यकता वर्तते? इत्थं शोधप्रश्नाः निर्मिताः विद्यन्ते। शोधस्य सीमाङ्कनं यद्विहितमस्ति तत्तु अस्मिन् शोधप्रबन्धे वैयाकरणसिद्धान्तकौमुद्याः पूर्वार्धभागे तत्रापि समासप्रकरणम् अतिरिच्य, इत्युक्ते समासप्रकरणे शोधकार्यं जातमस्ति इति धिया पूर्वार्धभागे समासप्रकरणस्य इत्युक्ते समासप्रकरणे अस्माभिः शोधकार्यं न करिष्यते, यतोहि तत्र शोधकार्यं जातमस्ति। शोधविधिः शोधकार्यमिदं मया सम्पादयिष्यते, तदर्थं कः शोधविधिः मया स्वीकृतः इति चेत् शोधकार्यं द्विधा विभक्तमस्ति, प्रयोगात्मकम् अप्रयोगात्मकं चेति। इदं कार्यम् अप्रयोगात्मकम् अस्ति, अतः अत्र शोधकार्यं सम्पादयितुं विश्लेषणात्मकविधेः समीक्षात्मकविधेः च प्रयोगो विधास्यते। अत्र उदाहरणत्वेन परिदृष्टमस्ति यत् अकसवर्णे दीर्घः इति सूत्रं वर्तते। इत्यस्मिन् सूत्रे अकः इति पदस्य ग्रहणं किमर्थं कृतमस्ति इति चेत् अत्र प्रतिवादिना अयं प्रश्नः
इत्युक्ते उद्भाव्यते यत् अकासवर्णे दीर्घः इत्यस्मिन् सूत्रे अक इति ग्रहणस्य प्रयोजनं किमिति। तत्र बाधेन उच्यते इत्युक्ते सिद्धान्तेन उच्यते हरये हरे धन ए अस्याम् अवस्थायां स्वर्णदीर्घः मा भवतु इत्येतदर्थम् अकः इति पदस्य ग्रहणं कृतमस्ति। यदि अकः इति पदस्य ग्रहणं न क्रियते चेत् सवर्णे अचिपरे पूर्वपरयोः दीर्घ एकादेशः स्यात् इति कदाचित् सूत्रार्थः स्यात्। इति सूत्रार्थे कृते सति हरे धने अस्याम् अवस्थायामपि दीर्घः स्यात्। अत्र तु ग्रन्थकर्तुः दीर्घत्वं नाभीष्टम्, अतः सूत्रे अकः इति पदस्य ग्रहणं कृतमस्ति। अकपरकत्वे एव स्वर्णदीर्घः भवतु इति कश्चन सन्देशः, अतः सूत्रे अकग्रहणस्य प्रयोजनम् अस्ति। इत्थं समेषामपि प्रत्युदाहरणानां पूर्वार्धभागे विद्यमानानां प्रत्युदाहरणानां समीक्षणम् अस्मिन् शोधप्रबन्धे भविष्यति। अध्यायविभागः अपि इत्थम् अग्रे कृतः वर्तते। सन्दर्भग्रन्थसूची बिब्लोग्राफी तत्र स्थापितमस्ति। अन्ते अभ्यर्थना अपि कृता वर्तते। शोधप्रबन्धोऽयं प्रत्युदाहरणानां समीक्षणम् इति शोधकशीर्षकम् अधिकृत्य केन्द्रीयसंस्कृतविश्वविद्यालयस्य वेदव्यासपरिसरस्य शिक्षाशास्त्री विद्याशाखायाः सहायकाचार्यस्य डॉक्टर पुरुषोत्तम महोदयस्य मार्गदर्शने इदं शोधकार्यं चिकीर्षामि इति।